ॐ श्रौत्रार्हन्ति जणैर्गुणैर्महर्षिभिरहृदिमन्तोष्टूयमानोऽप्यगुणो विभृविजयतेतरां पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र यङ्प्रकरणस्य समापनं गतपाठे अभूत्। अस्य यङ्प्रकरणस्य अन्तिमः सप्तमः पाठः अस्माकं क्रमे प्रवृत्तः अभूत्। तत्र आदौ तावत् स्वपि स्यमि व्येयाञ्ञङि इति सूत्रं वयं पठितवन्तः। सूत्रे परिगणिताः सन्ति ये धातवः, तेषां धातूनां यङि परतः सम्प्रसारणं भवति इत्युक्तम्। सोषुप्यते, सेसिम्यते, वेवीयते इति क्रमशः उदाहरणानि दृष्टानि। ततः नवशः इति सम्प्रसारणनिषेधः पठितः। वावश्यते इति रूपं तत्र साधितं। तदनन्तरं चायः की इति सूत्रं पठितं। यङि परतः चायर् इति धातोः स्थाने चाय इति वा धातोः स्थाने की इति आदेशः भवति इति सूत्रस्य अर्थः दृष्टः। चेकीयते इति रूपं साधितम्। ततः ईत्वविधायकं सूत्रं यङि परतः ईघ्राध्मोः इति पठितम्। घ्रा अपि च ध्मा अनयोः ईत्वं भवति। जे घ्रीयते, देध्मीयते इति रूपद्वयं क्रमशः दृष्टम्। ततः तत्र अयङ्गिङ्निति इति अन्तिमं सूत्रम् अस्य प्रकरणस्य दृष्टं। शीङः अयनादेशः स्यात् यादौ ङिति परे। अयङि सति शासय्यते इति रूपं तत्र साधितम्। अभ्यासः ह्रस्वः ततः गुणः इति एतद्वाक्यद्वयं तु ढौकृ त्रौकृ इति धातुद्वयस्य विषये कथितम्। डोढौक्यते, तोत्रौक्यते इति आभ्यां द्वाभ्यां धातुभ्यां तत्र यङन्तं रूपं साधितं। ढौकृ त्रौकृ इति च क्रमशः अत्र गत्यर्थकः धातुः भवति इति एतावान् विशेषः पठितः। गतपाठस्यन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। शासय्यते इति शीय इति स्थिते ईकारस्य ऐ, ततो द्वित्वे अभ्यासदीर्घः ढौकृधातोर्यङि विशेषमाः। अभ्यासस्य ह्रस्व इति द्वित्वे अभ्यासह्रस्वे उकारे तस्य गुणो यङ्लुकोः इति गुण इत्यर्थः। तोत्रौक्यते इति त्रौकेः रूपम् इति एतावत् पर्यन्तश्च व्याख्याभागः अस्माभिः पठितः। अयम् अन्तिमः पाठः यङ्प्रकरणस्य प्रवृत्तः अभूत्। यङ्प्रकरणं च सम्पन्नतां गतं बालमनोरमाव्याख्यासहितम्। अधुना अस्मत्पुरतः अग्रिमं यत् प्रकरणं भवति तत् प्रकरणं वर्तते यङ्लुक् प्रकरणम्। तत्र अस्य यङ्लुक् प्रकरणस्य अस्माकं क्रमे अधुना तावत् प्रथमः पाठः आरब्धो भवति। अस्य प्रथमस्य पाठस्य आरम्भे वयमादौ व्याख्यां पश्यामः। व्याख्यां पुरस्कृत्य ततः मूलं प्रविशामः। यतः सर्वत्र कुर्मः तद्वत् अत्रापि कथयति। अथ यङ्लुक् प्रक्रिया निरूप्यन्ते इति। यङ्लुक् प्रक्रियाः
अधुना निरूप्यन्ते। अस्माभिः प्रत्ययः यङ् इति पूर्वं सुपठितः, सम्यक्तया पठितः। तस्य यङः प्रकृते लुक् भवति, अतः इदं प्रकरणं यङ् लुक् प्रकरणं भवति। क्रियापदेषु क्रियापदानां स्वरूपे स्वभावतः एव भेदः भविष्यत्येव। यतः यङ् यदि न स्थितः तर्हि यकाराकारसङ्घातरूपः शब्दः क्रियापदेषु नैव श्रोष्यते। समीचीनं। तथापि तावानेव व्यत्यासः न, इतोपि कश्चन व्यत्यासः अत्र वर्तते। पूर्वं तु अस्माभिः आत्मनेपदत्वम् एव सर्वत्र लक्षितं। यङः ङित्वात् सर्वत्र आत्मनेपदप्रत्ययविधानमेव दृष्टं कृतं च। प्रकृते आत्मनेपदत्वं वा परस्मैपदत्वं वा इत्येतस्य विषयस्य अनुपदमेव स्पष्टता भविष्यति। आदौ तावत् यः यङ् प्रत्ययः धातोरेकाचो हलादेः क्रियासमविहारे यङ् इत्यनेन सूत्रेण क्रियते, क्रियासमविहारे अर्थे क्रियासमभिहारः च अस्माभिः सुष्ठुतया पठितः। तर्हि प्रकृते अस्य यङः लुक् केन सूत्रेण भवेत् तदर्थम् अग्रे सूत्रम् उच्यमानं वर्तते। प्रथमं सूत्रं भवति, अस्य सूत्रस्य समग्रे अपि यङ् लुक् प्रकरणे प्रवृत्तिः भविष्यति। यथा यङः विधायकस्य सूत्रस्य यङ् प्रकरणे सर्वत्रापि प्रवृत्तिः समभूत्, तद्वत् यङ् लुक् विधायकस्य अस्य सूत्रस्यापि अखिलेपि प्रकरणे अग्रे प्रवृत्तिः अवगन्तव्या। अपि च सर्वात्मना यङः लुक् भवति इत्यपि नास्ति। यदि यङः लुगेव स्यात् तर्हि यङन्तानि रूपाणि न खलु लभ्येरन्, न वा? अतः यङ् प्रत्ययान्तानि रूपाणि तु भवन्त्येव, यथा अस्माभिः पूर्वं पठितानि। यङ् लुगन्तानि अपि भवन्ति, नाम यत्र तत्र लुक् न भवति इति। तत् कथं नाम लुगयं पाक्षिकः, नाम सर्वात्मना यङः लुक् न भवति, क्वचित् भवति क्वचित् न भवति। क्वचित् नाम यङन्तानि अपि भवन्ति रूपाणि, यङ् लुगन्तानि अपि भवन्ति। एतादृशी व्यवस्था या वर्तते तस्याः अपि परिचयः अनुपदमेव सद्य एव विस्तरेण भविष्यति। सूत्रमस्ति यङोचि च इति। तत्र यङः इति षष्ठ्यन्तं पदं भवति। यङ् इत्येतस्य शब्दस्य अचि इति सप्तम्यन्तं पदं भवति। अच् इति शब्दस्य च इति अन्तिमम् अव्ययपदं सूत्रे वर्तते। वयं पश्यन्तः स्मः, इदं सूत्रं द्वैतीयिकं वर्तते, द्वितीयाध्यायस्थं वर्तते। तत्र द्वितीयाध्यायस्था अन्यापि अस्माभिः लुग् व्यवस्था तत्र पठिता वर्तते। सम्यक्। तत्र अतः तस्मिन् अध्याये इतः प्राक्तनानि यानि सूत्राणि वर्तन्ते ततः एव अत्र अनुवृत्तयः ग्राह्याः भवन्ति। एकस्य एव अनुवृत्तिः प्रायः अत्र अस्ति। अस्तु, पश्यामः व्याख्याता किं कथयति। अचि इति प्रत्ययग्रहणं न तु प्रत्याहारः। अचि इति इत्यत्र प्रत्ययः उच्यते।
इति विशेषः अस्ति अत्र। ऐरुणः अय्युण इति सूत्रस्य अ इत्यतः आरभ्य चकारेण अच् इति प्रत्याहारः यः साध्यते, सर्वेपि स्वराः तत्र अन्तर्भवन्ति, सः प्रत्याहारः अत्र नास्ति। अत्र अच् इति प्रत्ययः वर्तते, धातोः विधीयते यः प्रत्ययः, सः अयं प्रत्ययः वर्तते। तथा यथा नन्दिग्रहि पचादिभ्यो ल्यूणि ञचः कृत् प्रत्ययः अच् प्रत्ययः भवति। अतः सः अत्र ग्राह्यः इति, तस्य अचः अ इति अवशिष्यते। यथा पचति इति पचः, नन्दिग्रहि इत्यादि सूत्रेण पचद्वारा पच इति धातोः अच् इति प्रत्ययः भवति, तस्य अकारः अवशिष्यते। पच अ पच, कर्तृर्थे सः प्रत्ययः भवति। इतोपि विस्तरस्तु कृत् प्रकरणे ज्ञातः भविष्यति। भवतु। कुतः नाम अत्र प्रत्याहारः कुतः न गृह्यते, प्रत्ययः एव गृह्यते इत्यत्र इति कथमुच्यते, कथयति यङा साहचर्यात्। अचिति प्रत्ययग्रहणं न तु प्रत्याहारः, यङा साहचर्यात् नाम तत्र सहचरितयोः सहचरितस्यैव ग्रहणम् इति न्यायेन प्रकृते अचा सः यः चरति, नाम अत्र यः वर्तते अथवा गतिमान् वर्तते यङ्, तस्य सहचरः, तस्य साहचर्ये सति सहचरितस्य नाम तादृशस्य एव कस्यचित् अन्यस्य ग्रहणं भवति। सहचरितः कः भवेत्, प्रत्ययः एव भवेत्। समानधर्मी सहचरितः भवति, विरुद्धधर्मी अथवा विपरीतधर्मी अथवा अन्यधर्मी तत्र असहचरितः भवेत्। यङपि प्रत्ययः अतः अच् अपि प्रत्ययः, उभयोः प्रत्ययत्वधर्मः कश्चन समानः वर्तते, अतः सहचरितत्वम् अत्र वर्तते इति भावः। अतः अत्र अच् इति प्रत्ययः ग्राह्यः। समीचीनम्। अग्रे कथयति णक्षत्रियार्ष इत्यतः लुग् विधीयते, सूत्रं पूर्वम् अस्माभिः पठितं वर्तते। णक्षत्रियार्षयितो योनि लुगणियोः इति द्वैतीयकमेव सूत्रमिदं भवति। अतः ततः तस्मात् सूत्रात् प्रकृते लुकः अनुवर्तनं भवति। तदाह यङः अच् प्रत्यये लुगिति मूले सूत्रार्थः द्रष्टव्यः। यङः अच् प्रत्यये लुक् स्यात् इत्युच्यते। अच् प्रत्ययः यदा परतः भवति तदा यङः लुक् भवति इति। अग्रे कथयति चकारात् तं विनापि इति। अचि च नाम प्रकृते चकारग्रहणात् अयम् अर्थः स्वीक्रियते अथवा इदं व्याख्यानम् अत्र क्रियते यत् तं विनापि नाम तं नाम अच् इति प्रत्ययः यः वर्तते, परतः निमित्ततया प्रकृते यः परिगणितः, तम् अच् प्रत्ययं विना अपि अस्य यङः लुक् भवति इति भावः। तदेव कथयति अच् प्रत्ययाभावे अपि इत्यर्थः। बहुलं लुक् स्यात् इति। नाम एतादृश अर्थे नाम कथमेवम् अर्थः स्वीक्रियते, तत्र किं विनिगमकं भवति, किं चकारग्रहणेन तस्य अभावः अस्ति चेदपि तत्र यङः लुक् भवितुमर्हति वा, नाम अच् परतः नास्ति चेदपि यङः लुक् भवितुमर्हति वा इति चेत् तत्र प्रतिपाद्यते किं बहुलमिति। मूले उक्तं खलु सूत्रार्थकरणसमये चकारात् तं विनापि बहुलं लुक् स्यात् इति।
एवं खलु न वा? अतः प्रकृते बहुलग्रहणसामर्थ्यात् एतादृशः अर्थः लभ्यते। परन्तु इदं बहुलं कुतः आगतं तदपि अग्रे व्याख्याता स्पष्टीकरोति। नाम चकारग्रहणसामर्थ्यात् स्वीकृतं, परन्तु कुतः स्वीकृतं कथयति? चकारात् बहुलं छन्दसि इति पूर्वसूत्रात् बहुलग्रहणमपि अनुकृष्यते इति भावः। एवं खलु? एवञ्च अच् प्रत्यये तादाभावे अपि यङः बहुलं लुगिति फलितम्। एवं खलु? तेन कथयति लूयः यङन्तात् अचि। एवं खलु? लू धातुः वर्तते लूञ्छेदने, तस्मात् धातोरेकाचो हलादेः क्रियासमव्यवहारे यङ् इत्यनेन यङ् विधीयते। लूय इति जायते। सम्यक्। ततः तत्र कथयति यङः लुगभावपक्षे, नाम यङः लुक् यस्मिन् पक्षे न भवति अतो लोपे, अकारस्य लोपे सति अवगम्यते खलु? नाम लू य अस्ति यङ्, यङि परतः अदौ यङन्तः धातुः सम्पादनीयः। धातोः द्वित्वं संज्ञयोः लूलु य, लु य अभ्यासगुणः, गुणो यङ् लुकोः लोलु य, लोलु य। एवं खलु? कथयति यङन्तात् अचि, अच् प्रत्ययः अत्र तदेव कृत् प्रत्ययः। पचादित्वात् अच् वा अथवा अन्योपि कश्चन अच् भवितुमर्हति, तद्वयं अग्रे कृत् प्रकरणे विस्तरेण पठिष्यामः। अतः लोलु या आ अतो लोपः, यकारोत्तरवर्तिनः अकारस्य लोपः भवति। लोलु य आ, लोलु या इति रूपं, लोलु या इति रूपं लभ्यते। परन्तु एतत् कदा? लुगभावे, लुगभावपक्षे इति। बहुलं लुक् इत्युक्तं खलु? बहुलं लुक्, बहुलग्रहणसामर्थ्यादेव तत्र अत्र अर्थद्वयस्य प्राप्तिः भवति। अच् परतः अस्ति यदि तदा अपि यङः लुक् भवति, क्वचित् अच् परतः नास्ति चेदपि यङः लुक् भवति इति। अपि च अच् परतः अस्ति चेत् यङः लुक् भवति, क्वचित् अच् परतः सत्यपि यङः लुक् न भवति। एते बिन्दवः अत्र बुद्धौ स्थापनीयाः विशेषतया। पुनः कथयामि। एकं तु अच् परतः अस्ति चेत् यङः लुक् भवति, अच् परतः सत्यपि कदाचित् यङः लुक् न भवति। एवं रीत्या अत्र अवगन्तव्यं। सम्यक्। बहुलग्रहणसामर्थ्यादेव एतत् सर्वमपि लभ्यते। अतः अचि परतः लोलूयः, नाम पुनः पुनः लुनाति, अतिशयेन वा लुनाति यः सः लोलूयः इति भवति। सम्यक्। कथयति लुकि तु बहुलं लुक् इत्युक्तं खलु? नाम यस्मिन् पक्षे लुक् भवति, नाम लुकः पक्षः अलुकः पक्षः इति पक्षद्वयमपि प्रकृते बहुलग्रहणसामर्थ्यादेव उपपन्नं भवति। एवं खलु?
कथयति लुकितु लोलुव इति रूपं सिद्ध्यति। तत्र किं भवति? यङः लुक् जातः, लोलु इति जातः, नाम लोलूय अच्, यङः लुकि सति लोलु अ, ततः अचिष्णुधातुर्वायोरिवङो इत्यनेन उवङादेशौ भवति। लोलुव् अ लोलुव इति रूपं सिद्धं भवति। अतः लोलूयः इति यङ् अचिपरतः यङः अलुकि सति रूपं लोलुवः इति अचिपरतः यङः लुकि सति च रूपं भवति इति एवं रीत्या द्रष्टव्यम्। तदेव इदानीं यः विषयः मया किञ्चित् पूर्वमुक्तः तम् इतोपि व्याख्याता स्पष्टीकुर्वन्नस्ति अग्रे। तथा अच् प्रत्ययाभावे अपि बोभूयते बोभवीति इत्यादौ यङः लुग् विकल्पः सिद्ध्यति इति बोध्यम्। अत्र बहुलग्रहणसामर्थ्यादेव यङः लुक् व्यवस्था, नाम यङः लुकः विकल्पः सिद्ध्यति। क्वचित् प्रवृत्तिः, क्वचिदप्रवृत्तिः, क्वचिद् विभाषा इत्युक्तं खलु, विकल्पेन, एवं खलु। एवमस्ति। अच् प्रत्ययाभावेऽपि इति च अर्थः प्रकृते बहुलग्रहणसामर्थ्यादेव स्वीक्रियते। समीचीनम्। अतः बोभूयते इति यङन्तः इति यङ् प्रत्ययान्तं प्रत्ययान्तात् धातोः अपि क्रियापदं दृश्यते, एवं खलु। तदभावेऽपि बोभवीति इति अचिरेण इदं साधयिष्यते अस्माभिः अस्मिन्नेव प्रकरणे रूपं, तदपि सिद्ध्यति। बोभवीति इत्यत्र यङः श्रवणं नास्ति, प्रक्रिया तु अग्रे श्रोतव्या वर्तते, पठनीया वर्तते, बहवः सिद्धान्ताः च अत्र ज्ञेयाः वर्तन्ते। समीचीनम्। अग्रे उच्यते केचन विशेषाः इतोपि यङ्लुकः विषये उच्यमानाः वर्तन्ते। कथयति अनैमित्तिकोऽयम् इति, मूले पश्यन्तु। अनैमित्तिकोऽयम् अन्तरङ्गत्वात् अदादौ भवति इति। तत्र कथयति अच् प्रत्ययात् अन्यत्र बोभवीति इत्यादौ यङ् लुक् अनैमित्तिकः। तत्र किमपि परतः निमित्तं न अपेक्षितं, तथापि लुग् भवति इति अधुनैव अस्माभिः बहुलग्रहणसामर्थ्यात् एषा व्यवस्था भवति इति पठितं खलु। अच् प्रत्ययात् अन्यत्र बोभूयते, बोभवीति इत्यादिषु नैव बोभवीति इत्यत्र अच् प्रत्ययपरकत्वं न भवति, तत्र अच् प्रत्ययस्य विधानं न कुर्मः एव। लोलुवः लोलूयः लोलुवः इत्यादिषु भवति वा न वा। अतः अयम् अनैमित्तिकः अपि भवति। अनैमित्तिकोऽपि, अपि न, नाम नैमित्तिकोऽपि भवति, अनैमित्तिकोऽपि भवति। नैमित्तिकः यदा परतः अच् भवति तदा वयं लुकं कुर्मः, तदा अयं यङ् लुक् नैमित्तिकत्वं भजते। यदा परतः अच् न भवति, बोभवीति इत्यादिषु प्रयोगेषु साधयिष्यते अग्रे विस्तरेण। इदमपि ज्ञास्यते कथं तत्र अच् परकत्वं न भवति, न प्रक्रियाभेदः ज्ञास्यते। तत्र एषः यङ् लुक् अनैमित्तिकः भवति। अतः किमुच्यते, अनैमित्तिकोऽयम् अन्तरङ्गत्वात् आदौ भवति, क्षन्तव्यः, अदादौ इति न, आदौ, अनैमित्तिकोऽयम् अन्तरङ्गत्वात् आदौ भवति। एवं खलु कथयति। ततश्च परस्मादपि द्वित्वकार्यात् प्रागेव, एषः विषयः अत्र द्रष्टव्यः, अवधेयः। नाम संज्ञोः इत्यनेन यङ् लुक् द्वित्वादिकं क्रियते खलु। अतः तत्र उच्यते परस्मादपि
द्वित्वकार्यात् प्रागेव संज्ञोः इति षष्ठः विधिः खलु, षष्ठाध्यायस्थः। अयं लुक् तु द्वितीयाध्यायस्थः। अतः द्वित्वादिकार्यात् प्रागेव अन्तरङ्गत्वात् यङः लुग् भवति खलु। नाम आदौ लुगेव भवति इति भावः। ततः द्वित्वादि इति वस्तुतः स्थितिकथनम् इदम्, एवं खलु। तर्हि उपरि लोलूय लोलुव इति यत्र साधितं तत्र आदौ यङ्लुग् एव विधेयः। ततः परं द्वित्वादिकं प्रवर्तनीयम् इति। कुतः? अस्य अन्तरङ्गत्वं भवति। अन्तरङ्गत्वं कथं स्यात् इति कदाचित् अग्रे कथयन् अस्ति। कथयति, अच् प्रत्यये विधीयमानस्तु यङ्लुक् नैमित्तिकात् बहिरङ्ग एव। यदा अच् प्रत्ययस्य अपेक्षां करोति तदा तु द्वित्वापेक्षया अस्य बहिरङ्गत्वं भवति। ततश्च परत्वात् नित्यत्वात् आदौ द्वित्वे कृते, पक्षद्वयमस्ति अत्र भोः। नाम यत्र अस्य नैमित्तिकत्वात् बहिरङ्गत्वं भवति तत्र तु परत्वात् नित्यत्वात् च आदौ द्वित्वे कृते यङः लुकि अच् प्रत्ययमाश्रित्य प्राप्तः गुणः न धातुलोपार्धधातुके इति निषेधान्न भवति। बो भूय लोलुव बो एवम् अत्र लोलूव इति लोलूय इत्यादिषु इति भावः। न धातुलोपार्धधातुके इति च अस्माभिः पूर्वं पठितमस्ति। अस्तु, एवं खलु। न पठितमस्ति तद् अधुना पठिष्यते अग्रे, नाम अत्रैव। तत्र तोतोर्ति तोतूर्तः इत्यादीनि रूपाणि यदा साधयिष्यन्ते तदा इदं सूत्रम् अनुपदमेव अग्रे अस्माभिः पठिष्यते। एवं खलु। अचिरेण एव पठिष्यते। त्रिचतुराणि सूत्राणि पठित्वा अत्रैव पठिष्यामः। अस्तु, धात्वंशलोपनिमित्ते सति तत्र गुणवृद्धिः न स्तः इति वक्ष्यते अग्रे। अतः अत्र लोलूय इत्यादिषु अचि परतः गुणः न भवति इति। अस्तु, कथयति, अच् प्रत्ययस्य यङ्लोपनिमित्तत्वात् इति बोध्यम्। तद् नाम एतद् सर्वमपि न धातुलोपार्धधातुके इत्येतस्य व्याख्यात्वेन अथवा तस्य कार्यत्वेन अत्र उच्यमानं वर्तते। तदग्रे स्फुटीभविष्यति। समीचीनं। तर्हि एतावता किं तर्हि अस्माभिः ज्ञातं? नाम यत्र तु अच् प्रत्ययस्य अपेक्षाम् अयं यङ्लुक् करोति वानव, तत्र तु आदौ द्वित्वादिकं भवेत्। यतोहि तत्र बहिरङ्गत्वं भवति। उक्तमेव खलु, अच् प्रत्यये विधीयमानस्तु यङ्लुक् नैमित्तिकत्वात् बहिरङ्ग एव। ततश्च परत्वात् नित्यत्वात् आदौ द्वित्वे कृते यङ्लुक् इत्यादिकं भवति। परन्तु यत्र अस्य अच् प्रत्ययस्य अपेक्षा न भवति तत्र तु अस्य अन्तरङ्गत्वं भवति। अतः अन्तरङ्गत्वात् आदौ यङ्लुक् एव प्रवर्तनीयः इति बोभभीति इत्यादिषु। एवं खलु। अतः पक्षद्वयमपि अत्र उपस्थितं भवति। अग्रे कथयति, नन्वेवं सति यङ्लुकि संज्ञोः इति द्वित्वं न स्यात्। एवं खलु, सापि समस्या अस्ति खलु। कुतः? यङो लुकालुप्तत्वेन प्रत्ययलक्षणाभावात् इत्यत आह तत इति। ततः प्रत्ययलक्षणेन यङन्तत्वात् द्वित्वम् इति। कथयति, यङः लुगनन्तरम् इत्यर्थः। एवं खलु। कथयति, न लुमताङ्गस्य इत्यनेन हि लुमताशब्देन लुप्ते तन्निमित्तम् अङ्गकार्यं निषिध्यते। वानव, द्वित्वादिकं तु यङन्तकार्यं न तु यङ्निमित्तकम्। एवं खलु। द्वित्वादिकं तु यङन्तकार्यं वर्तते। द्वित्वादिकं तु यङन्तस्य कार्यं न तु यङ्निमित्तकम्।
एवं खलु यङि परतः तद्विध्यभावादिति भावः। एतदर्थं संज्ञयोः इत्येतस्य सूत्रार्थः सुष्ठु बुद्धौ स्थापनीयः, अन्यथा सर्वदा अत्र भ्रमः भवति। एवं खलु प्रत्ययलक्षणविषये क्लिष्टता अनुभूयते। किमुक्तं तत्र सन्नन्तस्य ञन्तस्य च प्रथम इति उक्तं, नाम सूत्रार्थं वयं जानीमः। सन्नन्तस्य ञन्तस्य च प्रथमस्य एकाचः द्वे स्तः अजादेस्तु द्वितीयस्य। सनि परतः यङि परतः इति नोक्तं, सन्नन्तस्य ञन्तस्य च। अतः नलुमताङ्गस्य इति प्रवृत्तिः अत्र न भवति, प्रवृत्तिः अत्र भवति इति न शङ्कनीयम्। प्रत्ययलक्षणत्वम् अत्र भवत्येव इति भावः। अतः यङ् लुकि सत्यपि प्रत्ययलक्षणं समाश्रित्य धातोः द्वित्वं भवति इति भावः। एवं खलु। यतः यङि परतः सः द्वित्वं तद्द्वित्वं न उच्यते, यङन्तस्य द्वित्वम् उच्यते। तद् संज्ञयोः इत्यत्र पठ्यते, पठितम् अस्माभिः सम्यक्। यङन्तत्वात् द्वित्वमिति तत्र कथयति व्याख्यातः। द्वित्वमिति न च एकाचः विधीयमानं द्वित्वं कथमिह यङ् लुकि स्यात्। एवं खलु। तत्र एकाचः एकाचो द्वे प्रथमस्य इति खलु उच्यते। प्रथमस्य एकाचः द्वे भवतः इति खलु उच्यते। तर्हि अत्र कः विषयः उच्यमानः अस्ति? न च एकाचो द्वे प्रथमस्य विधीयमानं द्वित्वं कथमिह यङ् लुकि स्यात्। तद्द्वित्वम् अत्र कथं यङ् लुक् प्रकरणे स्यात्। स्थिपा शपा इति निषेधात् इति वाच्यं। पूर्वम् अस्माभिः तत्र भवन्तः स्मरेयुः, एकाच उपदेशेनुदात्तात् भ्वादिप्रकरणे आरम्भे एव तत्र एकाचग्रहणसामर्थ्यात् कश्चन नियमः ज्ञाप्यते स्म। कः सः नियमः? तत्र स्थिपाशपानुबन्धेन निर्दिष्टं यद्गणेन च यत्रैकाचग्रहणं चैव पञ्चैतानि न यङ् लुकि, यत्रैकाचग्रहणं च पञ्चैतानि न यङ् लुकि इति खलु पठितं। तस्य किञ्चित् कानिचन ईषदीषत् तत्र उदाहरणानि अपि अस्माभिः स्मृतानि, व्याख्यायां दृष्टान्यासन्। अतः सा कारिका, सः नियमः अत्र सुष्ठु यङ् लुक् प्रकरणे स्मर्तव्यः। यदि तस्य स्मरणम् अधुना न जायमानं स्यात्, पुनः तत्र गत्वा तत्रत्यं विचारं पठित्वा अत्र आगच्छामः यदि, तर्हि अत्रत्या स्पष्टता अस्माकं स्यात्। अस्तु, पुनः पश्यन्तु। न च एकाचो द्वे प्रथमस्य, नाम नाम एकाचः विधीयमानं द्वित्वं, नाम तेन नियम्यते खलु द्वित्वम्। एकाचो द्वे प्रथमस्य अजादेर्द्वितीयस्य, तत्र एकाचः विषये कथमिह यङ् लुकि स्यात्। स्थिपाशपानुबन्धनिति निषेधः इति वाच्यं, तेन निषेधः खलु कृतः वर्तते। सः सिद्धान्तः एकाचः इति ग्रहणेनैव, एकाचग्रहणं क्व एकाचोपदेशेनुदात्तात् इति। तत्र एकाचग्रहणेन एव तत्र सूत्रकारेण स्वयमेव ज्ञापितं वर्तते खलु यत् इमानि कार्याणि, नाम एतत् पञ्चकं गृहीत्वा यत् कार्यं विधीयते तत् कार्यं यङ् लुक् प्रकरणे न भवति। तर्हि प्रकृते एकाचो द्वे प्रथमस्य इति नियमं पुरस्कृत्य प्रथमस्य एकाचः द्वित्वविषयः यः अस्ति सः अत्र न खलु प्रवर्तेत इति न वक्तव्यं। कुतः कथयति? गुणो यङ् लुकोः इत्यादि अभ्यासकार्यविधिफलेन द्वित्वनिषेधाभावज्ञापनादिति भावः अवगम्यते। गुणो यङ् लुकोः, यङ् लुकि च गुणः अभ्यासस्य विहितः वा न वा? इदानीं यदि प्रथमस्य एकाचः द्वित्वमेव न क्रियेत, अभ्यासप्राप्तिः कुतः स्यात्
एकाचो द्वे प्रथमस्य इति परिभाषां पुरस्कृत्य इति नियमं पुरस्कृत्य प्रथमस्य एकाचः इति द्वित्वमेव न क्रियेत तर्हि प्रथमः तर्हि तत्र गुणः इग् युक्तः गुणः नाम इक् प्रत्याहारस्थवर्णयुक्तः अभ्यासः कथं लभ्येत तादृश अभ्यासभावे तर्हि यङ्लुकि गुणो यङ्लुकोः इत्यनेन यः गुणः विहितः सः व्यर्थः खलु स्यात् इत्येतत् व्यर्थः सन् ज्ञापयति यत् प्रकृते नाम इत्यादि अभ्यासकार्यविधिबलेन तत्र इत्यादि आदिशब्देन प्रायः दीर्घोकितः इत्यादयः विधयः अपि ग्राह्याः अभ्यासबलेन द्वित्वनिषेधाभावज्ञापनात् नाम द्वित्वस्य निषेधस्य अभावः नाम अस्मिन् विषये एकाचः इति द्वारा तत्र क्षिपाशपानुबन्धेन निर्दिष्टं यद् गणेन च यत्रैकाचग्रहणम् इति निषेधः प्रकृते द्वित्वविषये न प्रवर्तते इति अन्यत्र तु प्रवर्तते यङ्लुकि तत्र एकाच इति आदाय अन्यानि यदि कार्याणि स्युः तत्र तु अयं निषेधः प्रवर्तत एव स च निषेधः अनुपदमेव अग्रे ज्ञातो भविष्यति एवं खलु एते सर्वेपि सैद्धान्तिकाः सन्ति विचाराः सूक्ष्मतया पुनः पुनः च चिन्तनं विधाय बुद्धौ स्थापनीयः येन अग्रे अस्मिन् प्रकरणे अस्माकं सर्वविधं सौकर्यं सर्वविधा स्पष्टता स्यात् समीचीनम् अग्रे कथयति अभ्यासकार्यमिति तर्हि यद्यपि व्याख्याता अथवा ग्रन्थकारस्तु निष्पन्नं क्रियापदम् अग्रे वदिष्यति वयम् अवगमनाय तं धातुमादाय इतः एव आरम्भं किञ्चित् कर्तुं शक्नुमः कथयति नाम भूधातुं स्वीकर्तुं शक्नुमः ततः यङ् प्रत्ययं कुर्मः धातोरेकाचोहलादेः क्रियासंव्यवहारे यङ् तस्य यङः यङोचिच इत्यनेन लुकम् आदौ कुर्मः प्रत्ययलक्षणं समाश्रित्य धातोः द्वित्वं कुर्मः भू भू इति जायते तत्र कथयति किम् अभ्यासकार्यमिति मूले उक्तं खलु कथयति गुणादीति भावः एवं खलु न ह्रस्वोऽपि भवति खलु तस्य ह्रस्वः ततः अभ्यासकार्यं नाम भो भू ततः अभ्यासे चर्चा इत्यादिकं पूर्वदेव बो भू इति जायते एवं खलु कथयति धातुत्वादिति मूले पश्यन्तु धातुत्वाल्लडादयः कथयति यङो लुकि सत्यपि प्रत्ययलक्षणमाश्रित्य यङन्तत्वात् लुगिति अदर्शनं जातं चेदपि प्रत्ययलक्षणत्वं कथं युक्त्या साधितं तत् पुरस्कृत्य प्रत्ययलक्षणमाश्रित्य यङन्तत्वं नाम यङन्तत्वम् अस्ति एव तस्य अदर्शनं केवलं जातं वर्तते तस्य अर्थः तस्य उपस्थितिः तत्र अदृश्यरूपेण अस्ति एव इति भावः यङन्तत्वात् सनाद्यन्ताः इति धातुत्वं सनाद्यन्ताधातवः इत्यनेन धातुत्वम् अत्र भवत्येव अत्रापि तत् पुनः कथयति नलुमताङ्गस्य इति विशेष सन्दर्भे विश्लेषणं करोति न च नलुमताङ्गस्य इति निषेधशङ्क्यः धातुसंज्ञायाः यङन्तधर्मत्वेन यङि परतः अङ्गकार्यत्वाभावात् इति यङि परतः धातुसंज्ञा वक्तव्या इति नास्ति खलु यङन्तस्य धातुसंज्ञा उच्यते खलु अतः अत्रापि नलुमताङ्गस्य इत्यस्य प्रवृत्तिः न भवति यतोहि यङि परतः अङ्गकार्यत्वस्य अत्र सर्वात्मना अभावः वर्तते इति भावः नाम तादृशः एव विचारः यः अचिरेण सद्यः एव पूर्वमस्माभिः अत्र विचारितः कथयति यङो ङित्वात् तदन्तात् आत्मनेपदमाशङ्क्याः एवं खलु इदानीं तर्हि यथा तत्र अस्माभिः यङ् प्रकरणे सर्वत्रापि यङ् प्रत्ययः वर्तते सः ङित् भवति अतः अनुदात्तङितात्मनेपदमित्यनेन सर्वत्रापि आत्मनेपदमेव अस्माभिः आश्रितं सर्वत्रापि आत्मनेपद
प्रत्ययान्तानि एव रूपाणि अस्माभिः यङ् प्रकरणे साधितानि। तद्वत् प्रकृते अपि यङ् इति प्रत्ययः लुकः अनन्तरमपि प्रत्ययलक्षणत्वेन आश्रीयमाणः एव अस्ति खलु। अतः प्रकृते अपि तत्र नाम आत्मनेपदप्रत्ययस्य एव यङ् लुकि अपि तत्र विधानं भवेत् खलु इति चेत् तथा न भवति। तथा तु अत्र न भवत्येव इति। तर्हि नाम तादृशी शङ्का यदि केनचन क्रियते तर्हि सा शङ्का अत्र न कर्तव्या। तस्याः शङ्कायाः समाधानम् समाधानम् अपि च समाधानपूर्वकं विशिष्टं च सिद्धान्तम् अत्र ग्रन्थकारः अग्रे कथयन् अस्ति इत्याह। किं शङ्कया आह शेषादिति मूले पश्यन्तु। शेषात् कर्तरि इति परस्मैपदम्। शेषात् कर्तरि परस्मैपदम् इत्यनेन अत्र परस्मैपदप्रत्ययविधानमेव भवति। इदानीं पुनः तत्र पूर्वपक्षः अस्ति अग्रे कथयति ननु शेषात् कर्तरि परस्मैपदम् इत्यत्र आत्मनेपदनिमित्तहीनः धातुः शेषः। सम्यक्। यङन्तधातुस्तु न तथा। नाम प्रत्ययलक्षणत्वं समाश्रित्य यङन्तधातुः यः वर्तते सः तु तथा नास्ति। अत्र तु प्रत्ययलक्षणत्वेन आश्रित्य ङित्वस्यापि लाभः भवति खलु। अतः ङित्वप्रयुक्तम् आत्मनेपदं भवेदेव खलु। आत्मनेपदनिमित्तहीनत्वं यङ्लुङन्तस्य धातोः वर्तते इति कथं वा उच्यते। कथयति यङन्तधातुस्तु न तथा आत्मनेपदनिमित्तङकारानुबन्धसत्वात् इत्यत आह। अतः कथयति किम् अनुदात्तङित इति तु नेति। मूले पश्यन्तु। अनुदात्तङित आत्मनेपदम् इति तु न। अनुदात्तङितः इति तु न। कुत इत्यतः नाम किमर्थं न तत् कथयति ङित्वस्येति। मूले द्रष्टव्यं। ङित्वस्य प्रत्यय अप्रत्ययसाधारणत्वेन प्रत्ययलक्षणा प्रवृत्तेः इति। नाम ङित्वं यद्वर्तते तदङित्वं प्रत्यय अप्रत्ययसाधारणत्वं भजते। ङित्वं प्रत्ययस्यापि भवति ङित्वम् अप्रत्ययस्यापि भवति वा न वा। इदानीं वयं यथा पश्यामः खलु इदानीं यङ् ङित् अस्ति। अयं कश्चन प्रत्ययः वर्तते। ङित् सर्वात्मना प्रत्ययः एव भवति इत्यपि नास्ति खलु। क्वचित् ङित् कश्चन आदेशः अपि भवति कश्चन आगमः अपि भवति। अनङ् अवङ् इत्यादयः अपि पठिताः खलु अस्माभिः। कथयति मूले पुनः पश्यन्तु तामेव पङ्क्तिं। ङित्वस्य प्रत्यय अप्रत्ययसाधारणत्वेन नाम ङित्वं यद् भवति तत् नाम कस्मिंश्चित् प्रत्यये कस्मिंश्चित् अप्रत्ययेपि विद्यमानः कश्चन धर्मविशेषः वर्तते। किं ङित्वं प्रत्यये एव भवति इति नास्ति। तर्हि प्रत्ययलक्षण अप्रवृत्तेः नाम यत्र एतादृश कस्यचित् नाम कस्यचित् प्रत्ययसाधारणत्वं भवति तत्र प्रत्ययलक्षणस्य प्रवृत्तिः न भवति। नाम ङित्वविषये प्रकृते प्रत्ययलक्षणस्य अप्रवृत्तिः वर्तते। केवले ङित्वविषये यङः प्रत्ययस्य प्रत्ययलक्षणत्वेन तु क्लेशो नास्ति। परन्तु यङ् इति प्रत्ययगतं यद् ङित्वं तद् ङित्वस्य अत्र प्रत्ययलक्षणत्वं न भवति इति इतोपि अत्र कश्चन विशेषः वर्तते। अतः सोऽयं विशेषोऽपि अत्र सूक्ष्मतया अवगन्तव्यः।
कथयति तदेव उपपादयति। किं यत्र हि इति मूले पश्यन्तु, यत्र हि प्रत्ययस्य असाधारणं रूपम् आश्रीयते तत्रैव तत् तत् किं प्रत्ययलक्षणत्वमिति तदग्रे उपपादयति, व्याख्याति व्याख्याता। यत्र हि इति मूले उक्तं खलु, किं यत्र हि प्रत्ययस्य असाधारणं रूपमाश्रीयते तत्रैव तत् इति एषा पङ्क्तिः अवगन्तव्या अस्ति। कथयति व्याख्याता, यत्र प्रत्यये लुप्ते अपि प्रत्ययमात्रवृत्तिधर्मपुरस्कारेण तम् आश्रित्य कार्यप्रवृत्तिः इष्यते तत्रैव प्रत्ययलक्षणम्। यथा राजा इत्यत्र। समीचीनं। तत्र कथयति राजा इत्यत्र बोधयति आदौ, नाम तत्र हि लुप्तं सुप्रत्ययं सुप् प्रत्ययं राजन् इति भवति खलु, तथा सुप्रत्ययः भवति, उपधादीर्घादिकं कृत्वा राजान् स् इति भवति खलु। तत्र हल्ङ्याभ्यो दीर्घात् सुतिसुवृत्तम् इत्यनेन लोपः क्रियते खलु। कथयति लुप्तं सुप्रत्ययं, नाम हल्ङ्याभ्यो इत्यादिना सुप्रत्ययस्य लोपः भवति, राजान् इति आयाति। सुप्रत्ययं सुप्त्वात्मकप्रत्ययमात्रवृत्तिधर्मपुरस्कारेण आश्रित्य सुबन्ततया पदत्वात् न लोपः प्रातिपदिकान्तस्य इति नकारलोपप्रवृत्तिः। एवं खलु। इदानीं सु इत्येतस्मिन् सुप्त्वधर्मः वर्तते, असाधारणधर्मः सः। यत्र हि प्रत्ययस्य असाधारणं रूपम् आश्रीयते, सु इति प्रत्ययगतं यत् सुप्त्वं वर्तते, एवं खलु। तर्हि तादृशं सुप्त्वं सु इति प्रत्यये वर्तते, तर्हि सुप्त्वव्यतिरिक्तः कश्चन सु इति नास्ति। एवं खलु। अतः अत्र प्रत्ययलक्षणत्वस्य प्रवृत्तिः भवति। एवं खलु। तदेव स्पष्टतया उक्तं खलु। तत्र हि लुप्तं सुप्रत्ययं सुप्त्वात्मकप्रत्ययमात्रवृत्तिधर्मपुरस्कारेण, नाम तत् सुप्रत्यये सुप्त्वात्मकप्रत्ययवृत्तिधर्मः यः वर्तते, नाम प्रत्ययत्वं तस्मिन् यः वर्तते, तत् प्रत्ययत्वं पुरस्कृत्य यत् प्रत्ययत्वं तस्मिन् सुप्रत्यये असाधारणत्वेन वर्तते। सुप्त्वात्मकप्रत्ययत्वं सुबन्ततया, तदा तस्य सुबन्तत्वं भवति, ततः पदत्वात् न लोपः प्रातिपदिकान्तस्य इति नकारलोपप्रवृत्तिः, नाम नकारलोपस्य प्रवृत्तिः तत्र भवति इति भावः। कथयति ङित्वं तु न प्रत्ययमात्रधर्मः। यथा सु इत्यत्र कश्चन प्रत्ययमात्रधर्मः वर्तते। तत्र तादृशं सुप्रत्ययं तादृशं सु इति शब्दस्वरूपं किं वयम् अष्टाध्याय्याम् अन्यत्र प्राप्नुमः वा? यस्य अप्रत्ययधर्मोऽपि कश्चन अस्ति। एवं खलु, नास्ति खलु। अतः सु इत्यत्र यत् प्रत्ययत्वं वर्तते सः कश्चन तस्य असाधारणधर्मः वर्तते, नाम तस्य कृते एव व्यवह्रियते, अन्यस्य कृते सुप्त्वेन सु
नाम नाम अन्यः तादृशः यः कोऽपि नास्ति यः अन्येन धर्मेण व्यवह्रियते। एवं खलु? तदेव कथयति ङित्त्वं तु न प्रत्ययमात्रधर्मः। यथा सु इत्यत्र सुप्त्वम् इति कश्चन प्रत्ययमात्रधर्मः, नाम सु इति प्रत्ययः भवति। नान्यः अन्यत्र कोऽपि सुप्रत्ययः वर्तते, तस्य अन्यविधः अपि कश्चन धर्मः अस्ति इति नास्ति। कथयति ङित्त्वं तु न प्रत्ययमात्रधर्मः। ङित्त्वं यद् वर्तते तत्तु प्रत्ययमात्रधर्मः नास्ति। कुतः? तद् मया किञ्चिदेव पूर्वमपि उक्तं, नाम यथा अनङ् अवङ् अवङ् स्फोटायनस्य अथवा अनङ्सौ इत्यादिकं तद्वत् अत्रापि कथयति। न प्रत्ययमात्रधर्मः ऋतेरीयङ् इत्यादि प्रत्ययेषु अप्रत्ययेषु अपि चित्रणादिषु सत्त्वात्। एवं खलु? तत्र ऋतेरीयं चित्रं सूत्रमेव वर्तते। ऋतेरीयं चित्रं पुनः पुङ् इति धातुः अपि वर्तते, तत्रापि ङित्त्वं वर्तते। पुङ् इति धातुः ङित्त्वं वर्तते। ऋतेरीयं इत्यत्र ङित्त्वं वर्तते। चित्रं इत्यत्रापि सोऽपि ङित्त्वं भजते। वा न वा? अपि च ऋतेरीयं इत्यत्र यः इयं कृतः सः तु आदेशः, सः प्रत्ययः नास्ति खलु। चित्रं इत्यत्र प्रकृतिः भवति वस्तुतः। तत्र पठिष्यते एकं सूत्रं, नमो वरिवश्चित्रङः क्यच् इति। नमस वरिवस चित्रम् इत्येतेभ्यः विकल्पेन क्यच् प्रत्ययः भवति इति। चित्रङ आश्चर्ये इत्यपि वचनं तत्र पठिष्यते। चित्रीयते इति रूपं साधयिष्यते। एवं ऋतेरियङ् इत्यस्ति। अत्रापि यः इयङ् वर्तते सः अपि आदेशभूतः। एवं पुङ् इति धातुः वर्तते, प्रकृतिभूतः भवति। तत्रापि ङित्त्वं वर्तते। एवं खलु? यथा सु इति प्रत्ययः तत्र सुप्त्वं भजते, सः तस्य कश्चन असाधारणधर्मः वर्तते। एवं खलु? एवं तथा प्रकृते नास्ति। ङित्त्वं केवलः यङ् एव भजते अथवा कश्चन प्रत्ययः एव भजते इति अस्ति खलु। ङित्त्वं कश्चन प्रत्ययः एव भजते इति सुप्रत्ययवत् न भवति। तत्र सु इति प्रत्ययः सुप्त्वं भजते, प्रत्ययातिरिक्तः कश्चन सु इति प्रत्ययत्वं सुप्त्वं न भजते। अतः सु इत्येतस्य तत्र सुप्त्वं किञ्चन असाधारणधर्मः वर्तते। तस्य सु इत्येतस्य प्रत्ययत्वं कश्चन असाधारण न प्रत्ययगतं सुप्त्वं किञ्चन असाधारणधर्मः वर्तते। ङित्तु तथा नास्ति। तदेव कथयति ङित्तु न प्रत्ययमात्रधर्मः। ऋतेरीयङ् इत्यादिषु इत्यादि प्रत्ययेषु अप्रत्ययेष्वपि चित्रणादिषु स्यात्। ऋतेरीयङ् इति खलु उच्यते। अयं तु प्रत्ययः एव वर्तते, आदेशः नास्ति। सूत्रमस्माभिः पूर्वं पठितं वर्तते खलु। तत्र इयं स्वार्थे अयं प्रत्ययः भवति। ऋतिः सौत्रः, तस्मात् इयं स्वार्थे भवति प्रत्ययः। अस्तु, तर्हि परन्तु चित्रणादेशे चित्रं नमो वरि वश्चित्रङः क्यच् इत्यत्र तु चित्रम् इति प्रकृतित्वेन गृहीतः ङित्। तत्र प्रत्ययः नास्ति। अतः एव कथयति प्रत्ययेषु अप्रत्ययेषु अपि चित्रणादिषु सत्त्वात्। कथयति ततश्च ञङि लुप्ते सति प्रत्ययलक्षणेन तमाश्रित्य
ङित्त्वप्रयुक्तं कार्यम् आत्मनेपदं न शङ्कितुं शक्यम् इति भावः। अयं सिद्धान्तः अस्ति। भाष्यादिषु कथितः सिद्धान्तः एव वर्तते। कः? यत् ङित्त्वस्य अप्रत्ययसाधारणत्वेन प्रत्ययलक्षण अप्रवृत्तेः यत्र हि प्रत्ययस्य असाधारणं रूपमाश्रीयते तत्रैव तत्। एवं वर्तते। अतः एतया युक्त्या प्रकृते ङित्त्वप्रयुक्तम् आत्मनेपदं न भवति। यतोहि ङित्त्वम् अत्र कश्चन नाम नाम ङित्त्वम् इति अप्रत्ययसाधारणत्वं भजते। अस्माकं कृते तु प्रत्ययस्य असाधारणं रूपम् अथवा असाधारणधर्मः एव कश्चन अपेक्षितः। आम्, यदि ङित्त्वं प्रत्ययस्य एव अभविष्यत्, प्रत्ययातिरिक्तस्य न भविष्यत्, तर्हि तु प्रकृते ङित्त्वप्रयुक्तम् आत्मनेपदं विधातुं शक्यते स्म। परन्तु न तथा। प्रकृते एवं युक्त्या वार्यते। नाम युक्त्या अत्र परस्मैपदविधानमेव क्रियते, आत्मनेपदविधानं न क्रियते इति भावः। एवं खलु। अग्रे कथयति, ननु यत्किञ्चित् धर्मपुरस्कारेण प्रत्ययाश्रयकार्ये प्रत्ययलक्षणं कुतो न इत्यत आह। नाम एषा अवतरणिका एव आदौ सम्यक्तया अवगन्तव्या, ततः अत्र विषयः अग्रिमः स्पष्टः भवति। नाम यत्किञ्चित् धर्मपुरस्कारेण, नाम केवलः प्रत्ययधर्मः यः वर्तते तमाश्रित्य एव कार्यं कुर्मः, प्रत्ययधर्मः यः नास्ति, नाम यत्र प्रत्ययधर्मः साधारणत्वं वर्तते तत्र वयं ङित्त्वम् आश्रित्य कार्यं न कुर्मः इति यत्र उच्यते, अस्तु अत्र यत्किञ्चित् धर्मं पुरस्कृत्य वदामः। प्रकृते ङित्त्वं ञङि प्रत्यये अस्ति एव खलु। सः तद्ङित्त्वम् अन्यत्र वा स्यात्, नाम अत्र तु अस्ति खलु। अतः अत्र प्रत्ययगतं ङित्त्वं वर्तते। प्रत्ययगतं ङित्त्वं पुरस्कृत्य वा वयं प्रकृते प्रत्ययलक्षणत्वं समाश्रित्य, नाम ङित्त्वविषये प्रत्ययलक्षणं समाश्रित्य आत्मनेपदविधानं कुर्यामः खलु। अतः न कर्तुं शक्यते खलु, कुतो न स्यात् इति तदेव अत्र अस्मिन् पूर्वपक्षे इदानीम् अग्रे उक्तं वर्तते। ननु यत्किञ्चित् धर्मपुरस्कारेण प्रत्ययाश्रयकार्ये प्रत्ययलक्षणं कुतो न, प्रत्ययलक्षणं कुतः न भवेत्, भवितुम् अर्हेत एव खलु इति चेत् न तथा, तथापि न भवति। अतः तत्र अग्रे इतोपि व्याख्यानम् उच्यमानं वर्तते। किं कथयति, अत एवेति। तत्र नाम इदानीं यत्किञ्चित् धर्मपुरस्कारेण प्रत्ययाश्रयकार्ये प्रत्ययलक्षणं न भवति इत्यत्र युक्त्या निरासः। नाम एवं रीत्या पूर्वपक्षिणा यः पूर्वपक्षः आरब्धः वर्तते तस्य पूर्वपक्षस्य युक्त्या निरासः अधुना अग्रे क्रियमाणः वर्तते। किमस्ति पश्यामः। अत एवेति मूले अवलोकनीयम्। अत एव सुदृशत्प्रासादः इत्यत्र अत्वसन्तस्य चाधातोः इति दीर्घो न इति अत्र उच्यते। तत्र अत एवेति नाम इत्येतस्य व्याख्याने कथयति व्याख्याता, प्रत्ययमात्रवृत्तिधर्मपुरस्कारेण प्रत्ययाश्रयकार्ये प्रत्ययलक्षण आश्रयणादेव इत्यर्थः। पुनः पठामः। प्रत्ययमात्रवृत्तिधर्मपुरस्कारेण, नाम यः सिद्धान्तः अस्ति एव, नाम यत्र प्रत्ययमात्रवृत्तिधर्मत्वं भवति, प्रत्ययसाधारणासाधारणत्वं न भवेत्, प्रत्ययत्वसाधारणासाधारणत्वं न भवेत्।
इति न भवति। नाम प्रत्यये अपि सः धर्मः भवति, अप्रत्यये भवति इति न भवेत्। प्रत्ययधर्मः एव सः भवेत् इति। प्रत्ययाश्रयकार्ये प्रत्ययलक्षण आश्रयणात् एव इत्यर्थः, नाम तादृश आश्रयणादेव इत्यर्थः। दीर्घो न। इदानीम् अत्र इतोपि अस्माभिः ज्ञातव्यं वर्तते, विशिष्टं व्याख्यानं पुरस्कृत्य अत्र अवगन्तव्यं वर्तते। तद् वयम् अग्रिमे पाठे पठिष्यामः। वस्तुतः प्रत्ययमात्रवृत्तिधर्मपुरस्कारेण इत्यतः एव वयम् अग्रिमपाठे पुनः पठिष्यामः व्याख्यायाम्। अपि च मूलस्य किं स्वारस्यं, कः अभिप्रायः, तं च अभिप्रायं वयं ज्ञातुं यत्नं करिष्यामः। अद्यतनः प्रथमः एषः पाठः अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिः दिवन्तोष्टुयमानोऽप्यगुणो विभृविजयते पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अधिकथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च अस्माकं क्रमे यङ्लुक् प्रकरणस्यास्य अयं प्रथमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।